సిద్ధిరస్తు ಮಾಡೋಣ ನಮ್ಮೆಲ್ಲರ ಪರವಾಗೂ शतको शुक्राणि गत्रैकं भवन्ति सर्वे वेदाः गत्रैकं भवन्ति सर्वे होतारो गत्रैकं भवन्ति समानसीन आत्मा जनानाम् अन्तः प्रविष्टः शास्ता जनानागुं सर्वा आत्मा सर्वाः प्रजा गत्रैकं चतुर्होतारो गत्र सम्पदं गच्छन्ति देवैः समानसीन आत्मा जनानाम् ब्रह्मेन्द्रवद्दिं जगतः प्रतिष्ठान् दिव आत्मानगं सवितारं बृहस्पतिं चतुर्होतारं प्रतिशोधक्लुप्तं वाचो वीर्यं तपसान्मविन्दशिखराय नमः पूजयामि सहस्रशीर्षाय नमः सहस्राणं पूजयामि चिदानन्दाय नमः सर्वाणि पूजयामि। ఇప్పుడు అష్టోత్తర శతనామం చెప్పడం జరుగుతోంది। श्रीबन्धुबान्धव्यशून्यजनबन्धुपदस्थिताय नमः श्रीरक्षणाहितायकसंरक्षणधुरन्धराय नमः श्रीसद्भक्तहृदयानतस्थसन्नाटप्रचोदकाय नमः श्री ओंकारनादध्वनितश्वासोच्छ्वासक्रियान्विताय नमः श्री सकलाचार्यसम्पूजनान्तजनतादण्डराजतमहाकृताय नमः श्री अहङ्कारविषा